ये आकाशवाणी दिल्ली है। लीजिए सुनिए माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद। मम प्रियाः देशवासिनः नमस्कारः। मन की बात प्रसारणे पुनरेकवारं देशस्य साफल्यानां देशवासिनां चोपलब्धीनां चर्चां विधास्यामः। विगतेषु सप्ताहेषु क्रीडा भवतु विज्ञानं संस्कृतिर्वा तत्र प्रभूतं तादृशं घटितमस्ति यस्य कृते प्रत्येकमपि भारतीयः गर्वितोऽस्ति। नातिचिरमेव शुभांशु शुक्लस्य अन्तरिक्षात् प्रत्यागमनमालक्ष्य देशे बहु चर्चा प्रावर्तत। यावदेव शुभांशुः भूमौ सकुशलम् अवातरत् जनाः आनन्दसन्दोहेन सम्भरिताः सञ्जाताः। प्रत्येकस्मिन् हृदये सुखोर्मयः प्रावर्तन्त। अखिलं राष्ट्रं गर्वाकुलं सञ्जातम्। अहं स्मरामि यत् 2023 ऑगस्ट मासे यदा चन्द्रयान तृतीयस्य सफलावतरणं सञ्जातमासीत् तदापि देशे नूतनैकः परिवेशः प्रावर्तत। विज्ञानम् अन्तरिक्षं चालक्ष्य बालेषु अभिनव जिज्ञासापि जागृता अस्ति। साम्प्रतं लघु लघु बालाः अपि घोषयन्ति यद् वयमपि अन्तरिक्षं यास्यामः, चन्द्रमसि अवतरिष्यामः, अन्तरिक्ष वैज्ञानिका च भविष्यामः। सखायः भवद्भिः इंस्पायर मानक इत्यभियानस्य अभिधानं श्रुतं भवेत्। इदं हि बालानां नवोन्मेषाणां प्रवर्धनाभियानमस्ति। अस्यान्तर्गतं प्रतिविद्यालयं 5 बालाः वृताः भवन्ति। एकैकः बालः नूतनं विचारं प्रस्तौति। साम्प्रतम् अनेन लक्षाधिकाः बालाः सहयुक्ताः सन्ति। चन्द्रयान तृतीयानन्तरं तेषां संख्या द्विगुणा सञ्जाता अस्ति। देशे स्पेस स्टार्टअप्स् इति अंतरिक्ष नवोन्मेष संस्थानां संख्यापि सजवं वर्धमाना अस्ति। 5 वर्षपूर्वं 50तोपि न्यूनतराः नवोन्मेष संस्थाः अवर्तन्त। अद्य केवलम् अंतरिक्ष क्षेत्रे 200अधिकाः नवोन्मेष संस्थाः वर्तन्ते। सखायः आगामिनः ऑगस्ट मासस्य 13 दिनाङ्के राष्ट्रियान्तरिक्ष दिवसः आपतति। भवन्तः अस्योत्सवं कथम् आचरिष्यन्ति? कोऽपि अभिनव विचारः अस्ति वा? कृपया मह्यं नमो ऐप् माध्यमेन अवश्यं प्रेषयन्तु। सखायः अद्य 21 भारते विज्ञानं नूतनोर्जया अग्रे सरति। कतिपयदिनपूर्वम् अस्माकं छात्रैः अन्ताराष्ट्रियायां रसायन ओलम्पियाड् स्पर्धायां पदकानि विजितानि वर्तन्ते। देवेश पंकजः, संदीप कुचिः, देवदत्त प्रियदर्शिः, उज्ज्वल केसरी चेतैः चतुर्भिः भारतस्य अभिधानं सुप्रकाशितमस्ति। गणितक्षेत्रेऽपि भारतेन स्वीयाभिज्ञानं दृढतरं कृतम्। ऑस्ट्रेलिया देशे आयोजितायाम् अन्ताराष्ट्रियायां गणित ओलम्पियाड् स्पर्धायाम् अस्माकं विद्यार्थित्रयेण रजतपदकद्वयं, कांस्यपदकं, 3 स्वर्णपदकानि चाधिगतानि सन्ति। सखायः आगामि मासे मुम्बईनगरे खगोलशास्त्रीयं, खगोलभौतिकीयं च ओलम्पियाड् द्वयम् आयोज्यमानमस्ति। एतयोः 60 देशानां विद्यार्थिनः भागं गृह्णन्ति। वैज्ञानिकाः अपि आगमिष्यन्ति। एतद्धि अद्यपर्यन्तम् आयोजितं बृहत्तमम् ओलम्पियाड् जातं भविष्यति। एतद्दृष्ट्या भारतमधुना ओलम्पियाड् चैतयोः द्वयोः क्रीडयोः कृते अग्रे सरति। मम प्रियाः देशवासिनः, अस्मान् गर्वेण पूरयित्री अन्यैका सूचना यूनेस्को पक्षतः समागता अस्ति। यूनेस्को संस्थया 12 मराठादुर्गाः विश्वदायस्थलत्वेन अभिज्ञाताः वर्तन्ते। एतेषु महाराष्ट्रे 11 दुर्गाः सन्ति, तमिलनाडुराज्ये चैकोऽस्ति। प्रत्येकं दुर्गेण सह इतिहासस्य पृष्ठैकं सम्बद्धमस्ति। प्रत्येकमपि पाषाणः ऐतिहासिक घटनायाः साक्षी वर्तते। सल्हेरदुर्गः यत्र मुगलजातीयाः पराजिताः, शिवनेरी यत्र छत्रपति शिवाजीराज्ञः जन्म अभवत्। दुर्गोऽयं शत्रुभिः अभेद्यः अवर्तत। खानदेरी दुर्गः समुद्रान्तर्वर्तीयम् अद्भुतः दुर्गः वर्तते। शत्रवः तं वारयितुम् इच्छन्ति स्म, परं शिवाजी महाराजः असम्भवं सम्भाव्यं विहितवान्। प्रतापगढ़ दुर्गः यत्र अफजल खानः पराजितः, तद्गाथायाः प्रतिध्वनिः आसाम्प्रतं दुर्गभित्तिषु समाहितोऽस्ति। विजयदुर्गः यस्मिन् गुह्यसुरङ्गाः अवर्तन्त। छत्रपति शिवाजी महाराजस्य दूरदर्शितायाः प्रमाणम् अत्र दृश्यते।
कतिपयवर्षपूर्वम् अहं रायगढं गतवान् आसम्। तत्र छत्रपति शिवाजी महाराजस्य प्रतिमा नमस्कृता आसीत्। एषः अनुभवः आजीवनं मया साकं स्थास्यति। सखायः, देशस्य अन्येष्वपि भागेषु एतादृशाः अद्भुताः दुर्गाः वर्तन्ते, यैः आक्रमणानि सम्मुखीकृतानि। वार्दलानां दुष्प्रभावः सोढः, परम् आत्माभिमानं नैवावनतम्। राजस्थानस्य चित्तौड़गढ़ दुर्गः, कुंभलगढ़ दुर्गः, रणथंभौरकोटः, आमेरकोटः, जैसलमेर दुर्गादयः तु विश्वप्रसिद्धाः वर्तन्ते। कर्णाटकस्य गुलबर्ग दुर्गः अपि अतीव विशालः अस्ति। चित्रदुर्गस्य दीर्घत्वमपि भवन्तं विस्मयपूरितं करिष्यति यत् तस्मिन् काले अयं दुर्गः कथं निर्मितः स्यादिति। सखायः, उत्तरप्रदेशे बांदा जनपदे कालिंजर दुर्गः अस्ति। महमूद गजनवी नैकवारम् एतद्दुर्गस्योपरि आक्रमणं कृतवान्, प्रतिवारं च असफलः अवर्तत। बुन्देलखण्डेऽपि ग्वालियर, झांसी, दतिया, अजयगढ़, गढ़कुण्डार, चन्देरी सदृशाः अनेके दुर्गाः वर्तन्ते। एते दुर्गाः केवलम् इष्टिका पाषाणानां रचनाः नैव वर्तन्ते, अपि त्वस्माकं संस्कृतेः प्रतीकरूपाः सन्ति। संस्कारः स्वाभिमानं चाद्यापि एतेषां दुर्गाणाम् उद्वर्तिभ्यः भित्तिभ्यः अवलोकयन्तौ स्तः। अहं सर्वानेव नागरिकान् एतेषां दुर्गाणां दर्शनार्थं, स्वीयेतिहासज्ञानार्थं, गौरवानुभवार्थं च आह्वयामि। मम प्रियाः देशवासिनः, कल्पयन्तु, प्रभातसमयः वर्तते। बिहारस्य मुजफ्फरपुर नगरमस्ति। 1819 ऑगस्ट मासे 11 तिथिरस्ति। प्रत्येकं वीथिः, प्रति चतुष्पथं, प्रत्येकं चलाचलं च स्तब्धमस्ति। तद्दिने जनानां नेत्राणि अश्रुपूरितानि आसन्, परं हृदयेषु ज्वाला दग्धमाना आसीत्। जनैः कारागारः आवारितः आसीत्, यत्र 18 वर्षदेशीयः युवकः आङ्ग्लियान् विरुद्ध्य स्वीयदेशानुराग प्रकाशनस्य मूल्यार्पणं कुर्वन् आसीत्। कारागारस्य अन्तर्भागे आङ्ग्लाधिकारिणः युवकम् उद्बन्धितुं सज्जतां विधीयमानाः अवर्तन्त। तस्य युवकस्य मुखे भयं नासीत्, अपितु अभिमानः प्रतिभासमानः दृश्यते स्म। सः गर्वः यः देशस्य कृते हुतात्मसु सञ्जायते। एषः वीरः शूरश्च युवकः खुदिराम बोसः आसीत्। केवलम् 18 वर्षाणाम् अवस्थायाम् असौ तादृशं साहसं दर्शितवान् येन अशेषदेशः विचलितः आसीत्। तदा वार्तापत्रैरपि प्रकाशितमासीत्। यदा खुदिराम बोसः उद्बन्धफलके गम्यमानः आसीत्, तदा तस्य मुखं सस्मितम् आसीत्। एतादृशीभिः असङ्ख्यात्माहुतिभिः शताब्दानां तपोभिश्च वयं स्वातन्त्र्यम् अधिगतवन्तः। स्वातन्त्र्यान्दोलनं हि देशभक्तैः स्वीयेन रक्तेन सिञ्चितमासीत्। सखायः, अनेनैव कारणेन ऑगस्ट मासः क्रान्तिमासः वर्तते। ऑगस्ट मासे प्रथमदिवसे लोकमान्य बालगंगाधर तिलकस्य पुण्यतिथि भवति। अस्मिन्नेव मासे अष्टमदिने गान्धी महात्मनः नेतृत्वे भारत छोड़ो आन्दोलनस्य आरम्भः जातः। तदनन्तरम् ऑगस्ट मासे एव 15 अस्माकं स्वातन्त्र्यदिवसः समापतति। यदा वयं स्वाधीनता सैनिकानां स्मरणं कुर्मः, तेभ्यः प्रेरणां प्राप्नुमः। परं सखायः, अस्माकं स्वातन्त्र्येण सार्धं देशविभाजनस्य पीडापि सम्बद्धा अस्ति। अतएव वयम् ऑगस्ट मासे 14 दिवसं विभाजन विभीषिका स्मृति दिवसत्वेन अपि आचरामः। मम प्रियाः देशवासिनः, 5+19 वर्षे ऑगस्ट मासे 7 दिनाङ्के अन्येका क्रान्तिः आरब्धा आसीत्। स्वदेश्यान्दोलनेन स्थानीय उत्पादनेभ्यः विशेषतश्च हस्तवेमोद्योगे नूतनोर्जा आपादिता आसीत्। अस्याः स्मृतौ देशे ऑगस्ट मासे 7 दिने राष्ट्रियः हस्तवेम दिवसः आचर्यते। अस्मिन् वर्षे ऑगस्टस्य 7 दिवसे राष्ट्रिय हस्तवेम दिवसस्य 10 वर्षाणि पूर्णानि जायन्ते। स्वातन्त्र्यान्दोलने यथा खादिजातेन स्वाधीनता संघर्षं नूतनोर्जया जवीकृतमासीत्, तथैव अद्य यदा देशः विकसित भारतत्वं प्रति अग्रेसरति, तदा वस्त्रक्षेत्रं देशस्य सम्बलं सञ्जायते। एतेषु 10 वर्षेषु देशस्य विभिन्न भागेषु अनेन क्षेत्रेण सम्बद्धैः लक्षशः जनैः अनेकाः साफल्यगाथाः अंकिताः सन्ति।
महाराष्ट्रस्य पैठण ग्रामस्य कविता धवले पूर्वं लघुकक्षे कार्यं करोति स्म। न तु स्थानमासीत् नैव सौविध्यं वा आसीत्। सर्वकारपक्षतः साहाय्यप्राप्त्यनन्तरं तस्याः प्रतिभा समेधमाना अस्ति। सा त्रिगुणाधिकम् अर्जयति। स्वीयनिर्मितानां पैठणी शाटिकानां विक्रयं करोति। ओडिशायाः मयूरभञ्जमण्डलेऽपि एतादृशी एव साफल्यगाथा वर्तते। अत्र 650 आदिवासीमहिलाभिः सन्थाली शाटिका पुनर्जीविता विहिता अस्ति। अधुना एताः महिलाः प्रतिमासं सहस्राधिकानि रूप्यकाणि अर्जयन्ति। एताः न केवलं वस्त्राणि निर्मान्ति अपितु स्वीयाभिज्ञानं च प्रतिष्ठापयन्ति। बिहारस्य नालन्दातः नवीनकुमारस्य उपलब्धिरपि प्रेरणास्पदा अस्ति। तस्य परिवारः परम्परया अनेन कार्येण सम्बद्धोऽस्ति। परं सर्वश्रेष्ठं वृत्तमस्ति यत् तस्य परिवारेण अधुना क्षेत्रेऽस्मिन् आधुनिकतायाः अपि समावेशः विहितोऽस्ति। साम्प्रतमेतेषां सन्ततयः हस्तवेमप्रविधेः अध्ययनं कुर्वन्ति। ख्यातैः निर्मातृभिः साकं कार्यं कुर्वन्तः सन्ति। एतत् परिवर्तनं केवलं परिवारस्यैव नास्ति अपितु परिवेशस्य अन्यान् अपि परिवारान् अग्रे सञ्चालयति। सखायः वस्त्रजातं हि भारतस्य उत्पादनक्षेत्रमेव नास्ति अपित्वस्माकं सांस्कृतिकस्य वैविध्यस्य दृष्टान्तमस्ति। अद्यत्वे वस्त्राणां परिधानानां च विपणिः सजवम् एधमाना वर्तते। अस्य विकासस्य भद्रतमः पक्षः अस्ति यत् ग्राम्याः महिलाः नगरीयाः परिकल्पयितारः वृद्धाः तन्तुवायाः नवोन्मेषकर्तारश्च सम्भूय एनम् अग्रे नयन्ति। अद्य भारते 3,000 वस्त्रनवोन्मेष संस्थाः सक्रियाः सन्ति। अनेकैः नवोन्मेषकर्तृभिः भारतस्य हस्तवेमाभिज्ञानं विश्वपटले उत्कृष्टतया स्थापितमस्ति। सखायः 47-200 विकसित भारतस्य मार्गः आत्मनिर्भरतायाः सहगामी वर्तते। अस्य चात्मनिर्भर भारतस्य बृहत्तमाधारः वोकल फॉर लोकल इति स्थानीयोत्पादानां प्राथम्यमस्ति। ये उत्पादाः भारतनिर्मिताः वर्तन्ते येषां च निर्माणे कस्यचित् भारतीयस्य स्वेदः संवलितोऽस्ति तेषामेव क्रयविक्रयौ करणीयौ स्तः। अयमस्माकं सङ्कल्पः भवेत्। मम प्रियाः देशवासिनः, भारतीय वैविध्यस्य सर्वाभिरामः आभासः अस्माकं लोकगीतेषु परम्परासु चावाप्यते। अस्यैव अङ्गभूतानि अस्माकं भजनानि कीर्तनानि च वर्तन्ते। अपि भवद्भिः कदापि श्रुतमस्ति यत् कीर्तनमाध्यमेन जनाः वनाग्निं प्रति अवगताः कार्यन्ते। भवन्तः कदाचित् विश्वासं नैव करिष्यन्ति, परम् ओडिशायाः चोञ्झर् जनपदे एकम् अद्भुतं कार्यं क्रियमाणमस्ति। अत्र राधाकृष्ण संकीर्तन मण्डली इत्याख्यं वृन्दमस्ति। भक्त्या साकमेव एतत् वृन्दम् अद्यत्वे पर्यावरण संरक्षणस्यापि मन्त्रजापं करोति। अस्य उपक्रमस्य प्रेरणास्वरूपा प्रमिला प्रधान महोदया वर्तते। वनानां पर्यावरणस्य च रक्षणार्थं तया पारम्परिकगीतेषु नूतनपदानि योजितानि, नूतनाः सन्देशाश्च समावेशिताः। तस्याः वृन्दं प्रतिग्रामं गच्छति, गीतानां माध्यमेन जनान् उद्बोधयति यत् वनाग्निना कियती क्षतिः भवति। एतद्दृष्टान्तं स्मारयति यदस्माकं लोकपरम्पराः विगतकालस्य गाथाः नैव सन्ति। एतासु अद्यापि समाजाय दिशाप्रदानस्य सामर्थ्यं विद्यते। मम प्रियाः देशवासिनः, भारतीयसंस्कृतेः विशालाधारः अस्माकं उत्सवाः परम्पराश्च वर्तन्ते। परमस्माकं संस्कृतेः जीवनस्य अन्यः पक्षः वर्तते, तद्धि स्वीयवर्तमानस्य इतिहासस्य च आलेखनं वर्तते। अस्माकं वास्तविकं बलं तज्ज्ञानमस्ति यत् शताधिकपाण्डुलिपीनां माध्यमेन संरक्षितमस्ति। एतासु पाण्डुलिपिषु विज्ञानमस्ति, चिकित्सापद्धतयो वर्तन्ते, सङ्गीतमस्ति, दर्शनं चापि वर्तते। सर्वाधिकं महत्वपूर्णस्तु सः विचारः वर्तते यः मानवतायाः भविष्यम् उज्ज्वलं कर्तुं शक्नोति। सखायः एतादृशस्य असाधारणज्ञानस्य अस्य दायस्य च संरक्षणम् अस्माकं सामूहिकं कर्तव्यं वर्तते। अस्माकं देशे प्रत्येकं कालखण्डे केचन एतादृशाः जनाः अभवन् यैः ज्ञानसङ्ग्रहस्य दायित्वं स्वीयसाधनारूपेण अभ्युपगतम्। एतादृशः एव प्रेरणास्पदः महानुभावः तमिलनाडोः तञ्जावुरस्य मणिमारान् वर्यः अस्ति। तेन अनुभूतं
यत् अद्यतन सन्ततयः यदि तमिल पाण्डुलिपीनां पठनं न ज्ञास्यन्ति तर्हि अनागते काले एतद् अमूल्यः दायः लुप्तः भविष्यति। अतः तेन सायंकालीनाः कक्षाः आरब्धाः, यत्र छात्राः, कार्यरताः, युवानः, शोधकर्तारः सर्वे चागत्य अध्ययनम् आरब्धवन्तः। मणिमारन् वर्यः जनान् शिक्षितवान् यत् तमिळ, सुवादियल् अथवा ताडपत्र पाण्डुलिपीनां पठनस्य अवबोधस्य च विधिः कीदृशः भवति। अद्य सुबहुः प्रयासैः अनेके छात्राः अस्यां विद्यायां पारंगताः वर्तन्ते। अनेकैः छात्रैस्तु एतासां पाण्डुलिपीनाम् आधारेण पारम्परिकचिकित्सापद्धत्यां शोधकार्यमपि आरब्धमस्ति। सखायः कल्पयन्तु, एतादृशः प्रयासः यदि अशेषदेशे क्रियते तदास्माकं प्राचीनं ज्ञानं केवलं भित्तिषु निरुद्धं नैव भविष्यति, तद्धि नूतनसन्ततीनां बोधविषयः भविष्यति। अनेनैव विचारेण प्रेरितेन भारत सर्वकारेण अस्य वर्षस्य आयव्ययपत्रके एकस्य ऐतिहासिकस्य प्रकल्पस्य ज्ञानभारतं मिशन् इत्यस्य घोषणा विहिता अस्ति। अस्मिन् अभियाने प्राचीनानां पाण्डुलिपीनाम् अङ्कीकरणं करिष्यते। एकस्य राष्ट्रीय अंकीय भाण्डारस्य स्थापनं करिष्यते, यत्र अखिल विश्वस्य विद्यार्थिनः, शोधकर्तारश्च भारतीय ज्ञान परम्परया संयुक्ताः भविष्यन्ति। मम निवेदनमस्ति यत् भवन्तः यदि एतादृशेन प्रयासेन सम्बद्धाः सन्ति, युक्ताः भवितुं वा इच्छन्ति तर्हि माइगोव इत्यत्र संस्कृतिमन्त्रालयेन वा साकम् अवश्यं सम्पर्कं साधयन्तु। यतो हि एताः केवलं पाण्डुलिपयः एव नैव सन्ति, भारतस्य आत्मजातस्य ते अध्यायाः वर्तन्ते ये अस्माभिः अनागताभ्यः सन्ततिभ्यः पाठनीयाः सन्ति। मम प्रियाः देशवासिनः, भवतः परितः कति प्रकारकाः पक्षिणः सन्ति इति यदि कोऽपि पृच्छति तर्हि किं वदिष्यन्ति भवन्तः? सम्भवतः एतदेव यत् प्रतिदिनं 5-6 वा पक्षिणः चटकाः वा पश्यामि इति। तेषु भवन्ति केचन ज्ञाताः, केचन च अज्ञाताः इति। परन्तु अस्मान् परितः कतिधाः पक्षिजातयः निवसन्ति इति ज्ञानम् अतीव रोचकं भवति। सद्यः एव एतावान् महान् प्रयासः कृतः अस्ति। तत् स्थलमस्ति असमराज्यस्य काजीरङ्गा राष्ट्रियनिकुञ्जम्। यद्यपि अभयारण्यमिदम् एकशृङ्गिभ्यः खड्गिभ्यः प्रसिद्धमस्ति, परन्तु सम्प्रति चर्चायाः विषयः अत्र तृणभूमौ निवसन्तः पक्षिणो वर्तन्ते। अत्र प्रथमवारं तृणभूमिपक्षिगणनायाः आयोजनं कृतमासीत्। भवन्तः एतद् ज्ञात्वा प्रसन्नचित्ताः भविष्यन्ति यद् अनया पक्षिगणनया 40 मितोऽधिकाः पक्षिजातयः अभिज्ञाताः। एतेषु अनेके दुर्लभपक्षिणः वर्तन्ते। कियन्तः पक्षिणः अभिज्ञाता इति भवन्तः अवश्यं चिन्तयिष्यन्ति। क्षेत्रेऽस्मिन् प्राविधिक्याः परिवर्तनं जातम्। पक्षिणां गणनादलेन ध्वन्यभिलेखनोपकरणानि स्थापितानि, ततः संगणकेन तेषां ध्वनेः विश्लेषणं कृत्वा कृत्रिम प्रज्ञायाः उपयोगपूर्वकं पक्षिणः केवलं तेषां ध्वनिभिरेव परिगणिताः। तेभ्यः किमपि व्यवधानप्रदानं विनैव। चिन्तयन्तु, यदा प्राविधिकी संवेदनशीलता च एकत्रं भवतः तदा प्रकृत्याः गहनावगमनं कियत् सुलभं भवति। अस्माभिः एतादृशानां प्रयत्नानां प्रोत्साहनं कर्तव्यम्, येन अस्माकं जैव विविधतया सह परिचयो भवेत्। आगामिनीं च सन्ततिमपि तया सह योजयितुं वयं शक्नुमः। मम प्रियाः देशवासिनः, यदा कदा बृहत्तमः प्रकाशः तत्र भवति यत्र अन्धकारः सर्वाधिकतया घनीभूतो भवति। झारखण्ड राज्यस्य गुमला मण्डलम् एतादृशमेकम् उदाहरणं वर्तते। कश्चन कालः आसीत् यदा क्षेत्रमिदं माओवादिनां हिंसायै प्रसिद्धमासीत्। बासिया खण्डस्य ग्रामाः निर्जनाः जायमानाः आसन्। जनाः भीताः सन्तः जीवमानाः आसन्। अत्र वृत्तितायाः काचिदपि सम्भावना नासीत्। भूमिखण्डानि रिक्तानि आसन्। युवकाश्च इतः पलायमानाः आसन्। परन्तु ततः सहसा शान्तस्य धैर्यपूर्णस्य च परिवर्तनस्य आरम्भः अभवत्। ओम प्रकाश साहू नामकः युवकः हिंसायाः मार्गं त्यक्तवान्। तेन मत्स्यपालनम् आरब्धम्। ततः तेन स्वीयसदृशाः बहवः सहकर्मिणः प्रेरिताः। तस्य प्रयत्नाश्च फलप्रदाः अभवन्। ये पूर्वं भुशुण्डिं धारयन्ति स्म ते अधुना मत्स्यजालानि धारयन्ति। सखायः ओम प्रकाश साहुवर्यस्य आरम्भः सुलभः नासीत्। विरोधः भयभर्त्सनाश्च आसन्, परन्तु तस्य साहसं भग्नं नाभवत्।
यदा प्रधानमंत्री मत्स्य संपदा योजना आगता तदा ते नूतनां शक्तिं लब्धवन्तः। तैः सर्वकार पक्षतः प्रशिक्षणं प्राप्तं, तडाग निर्माणार्थं सहायता प्राप्ता। अचिरादेव गुमला क्षेत्रे मत्स्य क्रान्तिः आरब्धा। अद्य बासिया खण्डस्य सार्धैकशततोऽधिकाः परिवाराः मत्स्यपालने सम्मिलिताः वर्तन्ते। बहवः जनाः सन्ति ये पूर्वं नक्सल संघटने आसन्, अधुना ते ग्रामे एव सम्मानपूर्वकं जीवनं यापयन्ति, अन्येभ्यः वृत्तितां च ददति। गुमला क्षेत्रस्य एषा यात्रा अस्मान् शिक्षयति यत् मार्गः यदि सम्यक् अस्ति, मनसि च विश्वासः अस्ति तर्हि अत्यन्तं दुष्कर परिस्थितावपि विकासस्य दीपः प्रज्वालयितुं शक्यते। मम प्रियाः देशवासिनः, भवन्तः जानन्ति वा यत् ओलम्पिक् क्रीडायाः अनन्तरं बृहत्तमः क्रीडा कार्यक्रमः कः इति? अस्य उत्तरमस्ति वर्ल्ड पुलिस एंड फायर गेम्स इति। सम्पूर्ण जगतः आरक्षकाः, अग्निशामकाः, रक्षिणश्च ये जनाः सन्ति तेषां मध्ये क्रीडा प्रतियोगिता भवति। समयेऽस्मिन् अमेरिकादेशे प्रतियोगिता आयोजिता, तत्र भारतेन च इतिहासः रचितः। भारतेन 600तोऽधिकानि पदकानि विजितानि। अस्माभिः 170 देशेषु शीर्षत्रयात्मकं स्थानं प्राप्तम्। एतैः गणवेशधारिभिः जनैः परिश्रमस्य फलम् अवाप्तम्। ये देशाय अहोरात्रं कार्यनिरताः भवन्ति ते अस्माकं सखायः इदानीं क्रीडाङ्गणे अपि ध्वजारोहणं कुर्वन्तः सन्ति। सर्वेषां क्रीडकानां प्रशिक्षणदलस्य च अभिनन्दनं करोमि। तथैव हि भवद्भ्यः एतदपि रोचकं भविष्यति यत् एषा क्रीडा स्पर्धा 1939 वर्षे भारते एव भविष्यति। सम्पूर्ण जगतः क्रीडकाः अस्मद्देशम् आगमिष्यन्ति। वयं तेभ्यः भारतस्य आतिथ्यं दर्शयामः, अस्माकं क्रीडा संस्कृतेः परिचयं च कारयिष्यामः। सखायः, गतेषु दिनेषु मया अनेकेभ्यः युवक्रीडकेभ्यः तेषाम् अभिभावकेभ्यश्च सन्देशाः प्राप्ताः। एतेषु सन्देशेषु तैः खेलो भारत नीतिः 25-2000 इत्यस्याः अति प्रशंसा कृता। अस्याः नीतयः ध्येयश्च स्पष्टः वर्तते यत् भारतं क्रीडा महाशक्तिः भवेदिति। ग्रामाः, निर्धनाः, कन्याश्च अस्य नीतेः प्राधान्यम् अस्ति। विद्यालयाः, महाविद्यालयाश्च इदानीं क्रीडां नित्यजीवनस्य दैनन्दिनजीवनाङ्गत्वेन स्वीकरिष्यन्ति। क्रीडा संबद्धाः स्टार्टअप इति नवोद्योग संस्थाः क्रीडा प्रबन्धनेन निर्माणेन वा संबद्धाः भवेयुः, तेषां सर्वविधतया साहाय्यं भविष्यति। कल्पयन्तु, यदा देशस्य युवकाः स्वकीयेन रैकेट, बैट, कन्दुक इत्यादिभिश्च क्रीडा सामग्रीभिः क्रीडिष्यन्ति तदा स्वावलम्बनस्य लक्ष्यं कियतीं महतीं शक्तिं प्राप्स्यति। सखायः क्रीडाः क्रीडाभावं जनयन्ति। क्रीडा स्वास्थ्यस्य, आत्मविश्वासस्य, सुदृढस्य भारतस्य च निर्माणस्य मार्गः अस्ति। अतः बहु क्रीडन्तु, सुबहु विकसन्तु। मम प्रियाः देशवासिनः, कदाचित् केभ्यश्चित् जनेभ्यः किमपि कार्यविशेषम् असाध्यमिव प्रतीयते यत् किमेतद् भवितुं शक्यते इति भवन्तः चिन्तयन्ति न वा? परन्तु यदा देशः एकत्वभावनया सम्मिलितः भवति तदा असम्भवमपि सम्भवं भवति। स्वच्छ भारत मिशन इत्यभियानम् अस्य बृहत्तमम् उदाहरणं वर्तते। अचिरादेव अभियानमिदं 11 वर्षाणि पूरयिष्यति, परन्तु तस्य शक्तिः, आवश्यकता च साम्प्रतमपि वर्तते। एतेषु 11 वर्षेषु स्वच्छ भारत मिशन इति जनान्दोलनं जातम्। जनाः तत् स्वकीयं कर्तव्यमिति मन्यन्ते। एषा एव हि वास्तविकी सार्वजनीन सहभागिता वर्तते। सखायाः प्रतिवर्षम् आयोजितेन स्वच्छ सर्वेक्षणेन एषः उत्साहः इतोपि वर्धितोऽस्ति। वर्षेऽस्मिन् देशस्य 4,400 नगराणि, उपनगराणि, 15 कोट्यधिकाः जनाश्च सर्वेक्षणेऽस्मिन् भागम् अगृह्णन्। एषा सामान्य संख्या नास्ति। अयं स्वच्छ भारतस्य स्वरः अस्ति। सखायाः स्वच्छताम् अभिलक्ष्य अस्माकं नगराणि, उपनगराणि च तेषाम् आवश्यकतानुगुणं, परिवेशानुगुणं च विभिन्नरीत्या कार्यं कुर्वन्ति। तस्य प्रभावश्च न केवलम् एतेषु नगरेषु एव सीमितः वर्तते, अपि तु सम्पूर्णः देशः एतान् समुपायान् स्वीकुर्वन् अस्ति। उत्तराखण्डे कीर्तिनगरस्य जनाः पर्वतेषु अपशिष्ट प्रबन्धनस्य नूतनम् उदाहरणं स्थापयन्तः वर्तन्ते। तथैव मंगलूरुनगरे जैविक अपशिष्ट प्रबन्धनस्य कार्यं प्राविधिक्या सहयोगेन क्रियते।
रोयिंग इति अरुणाचल प्रदेशस्य एकं लघुनगरं वर्तते। एकः कालः आसीत् यदा अत्र जनानां स्वास्थ्यस्य पुरतः अपशिष्ट प्रबन्धनं महत् समाह्वानभूतम् आसीत्। एतदर्थं जनाः स्वयमेव उत्तरदायित्वम् अगृह्णन् ग्रीन रोइंग इनिशिएटिव इत्यस्य आरम्भः अभवत्। ततः पुनर्चक्रितपशिष्टै उद्यानमेकं निर्मितम्। तथैव कराड विजयवाडयोः जलप्रबन्धनस्य अनेकानि नूतनानि उदाहरणानि निर्मितानि वर्तन्ते। अहमदाबाद नगरस्य रिवर फ्रंट इति नदीमुखस्य स्वच्छतया अपि सर्वेषाम् अवधानम् आकृष्टमस्ति। सखायाः भोपाल नगरस्य एकस्य समूहस्य नाम सकारात्मक सोच इति वर्तते, यस्मिन् 200 महिलाः वर्तन्ते। एताः न केवलं शुचीकरणं कुर्वन्ति अपितु विचारसरणीमपि परिवर्तयन्ति। सम्भूय नगरस्य 17 उद्यानानां स्वच्छीकरणं, वस्त्रस्यूतानां वितरणम्, एतासां प्रत्येकं पदक्षेपः एकः सन्देशः वर्तते। एतादृशप्रयत्नैरेव भोपालनगरमपि स्वच्छ सर्वेक्षणे बहु अग्रभूतमस्ति। लखनऊ नगरस्य गोमती नदी टीम इति समूहस्यापि समुल्लेखः आवश्यकः वर्तते। 10 वर्षेभ्यः प्रतिरविवासरं दलस्य अस्य जनाः अक्लान्ताः सन्तः अविरमिताश्च स्वच्छताकर्मणि निमग्नाः वर्तन्ते। छत्तीसगढ़स्य बिल्हा इत्यस्य उदाहरणमपि दिव्यमस्ति। पूर्वमत्र महिलाः अपशिष्ट प्रबन्धने प्रशिक्षिताः सम्भूय ताः नगरफलकमेकं परिवर्तितवत्यः। गोवा राज्यस्य पणजी नगरस्य उदाहरणमपि प्रेरणादायकमस्ति। तत्र अपशिष्टं 16 वर्गेषु विभज्यते, तस्य नेतृत्वमपि महिलाभिः क्रियते। पणजी नगरं तु राष्ट्रपति पुरस्कारमपि प्राप्तवत्। सखायाः स्वच्छता केवलम् एकवारीयम् एकदिवसीयं वा कार्यं नैव वर्तते। यदा वयं वर्षस्य प्रतिदिनं प्रतिसमयं स्वच्छतायै प्राधान्यं दद्मः तदा एव देशः स्वच्छः भविष्यति। सखायाः श्रावणमासस्य वर्षाबिन्दूनां मध्ये देशः पुनः उत्सवानां वैभवेन अलङ्कृतः भविष्यति। अद्य हरियाली तीजः, ततः नागपञ्चमी, ततः रक्षाबन्धनं, ततः जन्माष्टमी अस्माकं नटखट कान्हा इत्यस्य जन्मोत्सवः वर्तते। एते सर्वे उत्सवाः अत्र अस्माकं भावैः सह सम्बद्धाः सन्ति। ते प्रकृत्या सह सम्बन्धस्य सन्तोलनस्य च सन्देशमपि ददति। उत्सवकालेऽस्मिन् भवद्भ्यः सर्वेभ्यः हार्दिक्यः शुभकामनाः विलसन्तु। मम प्रिय सखायाः, भवन्तः स्वकीयान् विचारान् अनुभवान् च अस्माभिः सह परिवेशयन्तः सन्तु। देशवासिनां काभिश्चन नूतनोपलब्धिभिः प्रेरणैश्च सह अग्रिमे मासे वयं पुनर्मिलामः। आत्मनः ध्यानं कुर्वन्तु। बहुशः धन्यवादाः। अभी आप माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद सुन रहे थे। ये कार्यक्रम आकाशवाणी के दिल्ली केंद्र से प्रसारित किया गया।